यजन्ति सप्तयोनीरावृणस्वाहृतेन स्वाहा। अग्नये सप्तवदैदं नमः। पूर्णाहुतिमुत्तमाञ्जुहोति। सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। यज्ञ भगवान् की, गणेश भगवान् की। वसोर्धाराञ्जुहोति वसोर्मेधारा सदिति वा एषा हूयते घृतस्य वा एनमेषा धारा मुष्मिन् लोके बिम्बमानोपतिष्ठत। आज्येन जुहोति तेजो वा आज्यन्तेजो वसोर्धारा तेजसैवास्मै तेजोपरुन्धेथो कामा वै वसोर्धारा कामानेवावरुन्धे स्वाहा। पूर्णादिमुहूर्तस्तु मुहूर्तोऽस्तु। अस्मिन् मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूलिता फलसिद्धिरस्तु। यज्ञेश्वर भगवान् की, महागणपति भगवान् की।